श्रूयते वा? श्रूयते स्वामी। नैयायिका वा ननु शाब्दिका वा त्रयीशिरस्तु श्रमशालिनो वा पादाहवे बिभ्रति जैमिनीय न्यायोपरोधे सति मौनमुद्राम्। स्वामी, नैयायिकाः वा भवन्तु, वैयाकरणाः वा भवन्तु, उपनिषदां परिश्रमकर्तारः वेदान्तिनो वा भवन्तु, तेषां वादरूपे युद्धे जैमिनि महर्षि प्रणीत न्यायानामेव तत्र अधिकरणैरेव मौनमुद्रां धारयन्ति। नाम यदा प्रमाणं तत्र नैयायिकैर्वा वैयाकरणैर्वा वेदान्तिभिर्वा वक्तुं न शक्यते, ते एव परस्पर पूर्वपक्ष उत्तरपक्षरूप युद्धं मध्ये मीमांसाशास्त्र अधिकरणैरेव मौनमुद्रा धारणं क्रियते। नाम तेषामेव नाम नैयायिकाः वा तत्र भाषणं कुर्वन्ति, वादं कुर्वन्ति, मीमांसका न कुर्वन्ति। कुतः इत्युक्ते ते तावत् न्याय तत्र मीमांसा न्यायः इत्येव उच्यते। अतः तेन न्यायेन ते वादप्रतिवादेषु चर्चां कुर्वन्ति इति अस्य श्लोकस्य सामान्य अर्थः। यच्च मीमांसकेषु दोष उद्घाटनं तदज्ञानतः। मीमांसकानां मते यद् दोषम् आरोपितं तद् अज्ञानात् कृतं। कुतः इत्युक्ते भगवदनभ्युपगमनं दैवतचिन्तनचिह्नवं चेषां कर्म श्रद्धावर्धक तत्प्राधान्य प्रदर्शनायैव। स्वामी, ते तावत् किं कुर्वन्ति? ब्रह्मैव नाभ्युपगतः पुरुषोत्तम इति आरम्भः कृतः खलु। अतः तत् खण्डनपरः अयं किम् इत्युक्ते ते मीमांसकाः तावत् परब्रह्म नाङ्गीकुर्वन्ति। एवं देवतानामेव अपलापः चैतन्यं वर्तते। यदि एतद्वयं यज्ञादिरूपकर्माणि एव श्रद्धा देया, तादृश यज्ञादिकर्मणः प्राधान्यं तैः अङ्गीकृतं। नाम भगवदाराधनरूपं प्रीतिरूपापन्नज्ञानं मोक्षं ददाति इति वेदान्तिनः वदन्ति। तर्हि भगवदाराधनं किं रूपम् इति जिज्ञासायां यागादिरूपमपि वर्तते। यज्ञादिकर्मसु अपि अस्माकं श्रद्धा विधेया इति प्रदर्शनार्थं मीमांसकाः यागस्य प्राधान्यम् अङ्गीकृतवन्तः इति श्लोकार्थः। श्लोकार्थः अवगतः वा? अवगतं स्वामी। नाम मीमांसकाः ईश्वरां नाङ्गीकुर्वन्ति। अस्तु, देवतासु कार्यादिकं न, परन्तु यज्ञादिकर्मसु श्रद्धा अस्माकं ध्येया इति तेषाम् अभिप्रायः। अनन्तरं पुनरालोच्य स बहुमानम्। इदानीं किम् आगमरूपविचारिण् अधिकरणतः शिक्षितविपक्षे स्वामिनि दैविनि योगिन्यपि राज्यति हृदयमस्मदीयमिदं। स्वामिन् आगमरूपे विचारिणी। आगमः नाम वेदः, वेदरूपविचारः। वेदः विधि अर्थवाद मन्त्ररूपेण विचारणं भवति। मीमांसायां विधिरूपेण विचारः। विधिः अपूर्वविधिः, नियमविधिः, परिसंख्याविधिः इति मीमांसायां विधिस्वरूपनिरूपणम् अस्ति। विधिरसायनम् इति एकः ग्रन्थः अपि पृथक् वर्तते। अनन्तरम् अर्थवादः चतुर्विधः, पुराकल्पः इत्यादि रूपेण अर्थवादस्य चातुर्विध्यम् उक्तमस्ति। एवं मन्त्रः श्रुति प्रयोक्त्री विनियोक्त्री इत्यादि रूपेण मन्त्रस्य त्रैविध्यम् उक्तम्। एवं रूपेण आगमरूपविचारिणी, आगमरूपविचारं यत्र क्रियते एवं अधिकरण सहस्र शिक्षित विवक्षे। मीमांसायां तावत् सहस्रम् अधिकरणानि वर्तन्ते। अवगतं वा? अविनाशित्वं, सच्चिदानन्दरूपत्वं,
मुक्तिप्रदत्वम् इत्यादिकं विचारयति। एवम् अधिकरणसहस्राणां तत्र शिक्षणेन स्वामिनि जैमिनि योगिनि स्वामिनि नाम वेदोक्तकर्मणां यथार्थवेत्ता ये भवन्ति जैमिनि महर्षयः तेषां तावत् अस्मदीयम् इदं हृदयं रज्यते अस्माकं यत् हृदयं वर्तते तेषां रज्यते रमुक्रीडायां नाम मीमांसाशास्त्रे क्रियते त्रयः विचारः क्रियते किं विधि उत्तवाद मंत्र विनियोग रूप आगम विचारः अधिकरणसहस्रैः निरूपितः जैमिनि मते योगिनि अपि अस्मदीयं हृदयं नाम जैमिनि मतम् एवम् अत्र सहस्र अधिकरणैः वेद अर्थ वेदमन्त्रार्थः विचारितः अतः इदं मीमांसाशास्त्रम् अस्माभिः अङ्गीकर्तव्यम् इति तात्पर्यम् अवगतं वा ब्रह्मसूत्रे पंचशतमेव सूत्राणि सन्ति वा कथं जैमिनीये तावत् अधिकं वर्तते जैमिनीये सहस्रम् अधिकरणम् इत्युक्ते बहु अधिकरणेषु बहूनां सूत्राणां विचारः कृतः वर्तते जैमिनी द्वादश अध्याये गणितम् इदं मीमांसाशास्त्रं तत्र अध्यायभेदेन अधिकरणेषु भेदः वर्तते प्रत्येकस्यापि अधिकरणस्य सूत्रेषु अपि भेदः दृश्यते मीमांसायाम् अतः सहस्राधिकरणं नाम मीमांसा इत्युक्ते न्यायः इत्येव मीमांसा न्यायः इति अतः प्रत्येकस्मिन् अधिकरणे एकः न्यायः जैमिनिना प्रदर्शितः अतः मीमांसा न्यायः इति उच्यते जैमिन्या अनुसृतम् अधिकरणं सहस्रं नास्ति न सहस्रमस्ति सहस्रम् अधिकरणानि वर्तन्ते तत्र जैमिनीय अत्र मीमांसायां पाठमीमांसका संग्रहं किञ्चित् मीमांसा विषये किञ्चित् संग्रहं कथयामि पूर्वमीमांसायां जैमिनि महर्षिणा यत् सूत्रं प्रणीतं तत्र माधवाचार्याः इति न्यायमाला इति एकं ग्रन्थरत्नं रचयामासु तत्र सहस्रम् अधिकरणं तत्र तैः लिखितमस्ति तत्र प्रत्येकस्यापि अधिकरणस्य नामापि वर्तते तैः नाम वेदे यस्य वाक्यस्य स्वीकारः कृतः यागेषु तेषां कथम् उपयोगः इति विचारः तत्र वर्तते तत्र के कुर्वन्ति इति अनन्तरश्लोके कथयन्ति पश्यन्तु सबरकुमारि लघुरवो मण्डन भवदेव पार्थसारथयाः अन्ये च विश्वमान्या जयन्ति तन्त्राणमाणतन्त्रास्ते स्वामी पूर्वमीमांसायां तन्त्राणमाणतन्त्राः इत्युक्ते एते सबरस्वामी इति साबरभाष्यम् इति उच्यते कुमारिल भट्टः एवं भवदेव न श्रूयते स्वामी अधिकरण रत्नमाला इत्यादि सूत्रमस्ति नाम पश्यन्तु मीमांसा सूत्रभाष्यम् अधिकरणम् अधिकरण रत्नमाला इति ग्रन्थकर्ता एवं अप्पय्य दीक्षितादयः अपि तत्र मीमांसायां सिद्धाः वर्तन्ते मीमांसा तत्र अनुभूतं सर्वलोकपूज्याः वर्तन्ते सकल वैदिक
कर्म प्रवर्तकत्वा श्रूयते सम्यक् न श्रूयते भवान्। इदानीं कट् जातं पुनः आगतम्। इदानीं पश्यन्तु वैयाकरणवर्णनम् इति वैयाकरणानां निरूपणं क्रियते। वैयाकरणानां विषये बहवः दोषाः अत्र निरूपिताः। अहं किञ्चिदेव अद्य प्रस्तौमि। अस्तु यदि विमानम् अन्यतो गमयन् पार्श्वतो दृष्ट्वा परिहासं करोति, एतत् अस्माकं गुरवः यदा पाठितवन्तः तदानीं किञ्चित् स्वारस्येन कथयन्ति, तत् स्मरामि वा इति पश्यामि। तत्र किञ्चित् कष्टं भवति। कमलवेल्ली मैडम कदाचित् जानन्ति इति मन्ये। दिड्डानञ्जद्वय सच्छत् चुटु नसिंहसोः तिप्तज्जिसिप्तस्तमित् भस्मस्तानि च वृष्टुनाष्टुरतैन्य सश्चोच्चटोचातिथि तोपो व्योर्वलिवृद्धिरेचि यजिभं दादा गोधाम्ना झलात् इत्येते दिवसान् नयन्ति कतिचित् शब्दान् पठन्तः कटून्। स्वामिन् मैडम अन्यदा न चिन्तनीयं। श्वः इदं पश्यामः इति। श्वः निश्चिते समये आरम्भं 6:05 प्रायः 6:05 वा 6:10 कुतः इत्युक्ते एतत् सूत्रस्य व्याख्यानं बहु कर्तव्यमस्ति। अतः श्वः कथयामि। आम् सर्, धन्योऽस्मि स्वामी। धन्योऽस्मि स्वामी।